श्री रामदूत अंजनेयं स्तोत्रम्। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णद्रष्टाकरालं रं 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 रम्यतेज गिरिचनलकरं कर्पितपञ्चादिवक्त्रं रं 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 राजयोगं सकलभूषनिधिं सप्तवेदाध्यभेदं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खङ्ग्रहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटमाय मायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्पपूज्यार्तितामङ्गलम् इं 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 सिंहनादम् अमृतकरतलम् आदित्यन्तप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिमितं शास्त्रसम्पदकरीयं सं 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 सामवेदं निपुलं सुललितं नित्यस्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं विस्फुटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवननिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि। इति श्री रामदूतस्तोत्रम्।